अवतारश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिना ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवानगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्म प्रकाशकः। मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः स विज्ञेय साङ्ख्येभ्यः सिद्धिदायकः। लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः। आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते। विकटो नाम विख्यात कामासुरप्रदाहकः। मयूरवाहनश्चायं सौरमात्मधर स्मृतः। विघ्नराजावतारश्च शेषवाहन उच्यते। ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः। आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकः। एषां भजनमात्रेण स्वस्वब्रह्मप्रधारका। स्वानन्दवासकारी स गणेशान् प्रकथते। स्वानन्दे योगिर्भिदृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृताः। स्वानन्दभजनेनैव लीलास्तत्र भवन्ति। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधि प्राप्यते जनैः। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्ति प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पतिवाचकः। तत्र शान्ति समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथते। शान्तिनानां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परं ब्रह्म ब्रह्मभूतिरनामयम्। तेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सते लिखं भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं धनधान्यसमृद्ध्यादिप्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं भक्तिदृढकरं चैव भविष्यति न संशय। इति मुद्गलपुराणान्तर्गतं गणेशावतार स्तोत्रं सम्पूर्णं। स्तोत्रं सम्पूर्णम्। अनन्ता अवतारश्च गणेशस्य महात्मनः न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान् अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिना ब्रह्मधारकः मत्सरासुरहन्ता स सिंहवानगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः मदासुरस्य हन्ता स आखुवाहनगः स्मृतः। महोदर इति ख्यातो ज्ञानब्रह्म प्रकाशकः मोहासुरस्य शत्रुर्वै आखुवाहनगः स्मृतः। गजाननः सविज्ञेय सांख्येभ्य सिद्धिदायकः लोभासुरप्रहर्ता च मूषकगः प्रकीर्तितः। लम्बोदरावतारो वै क्रोधसुरनिबर्हणः आखुगः शक्तिब्रह्मा सन्तस्य धारक उच्यते। विकटो नाम विख्यात कामासुरप्रदाहकः मयूरवाहनश्चायं सौरमात्मधर स्मृतः। विघ्नराजावतारश्च शेषवाहनमुच्यते ममासुरप्रहन्ता स विष्णुब्रह्मेति वाचकः। धूम्रवर्णावतारश्च भीमानासुरनाशकः आखुवाहनतां प्राप्तः शिवात्मकः स उच्यते। एतेष्टौ ते मया प्रोक्ता गणेशांशा विनायकः एषां भजनमात्रेण स्वस्वब्रह्मप्रधारका स्वानन्दवासकारी स गणेशां प्रकथते। स्वानन्दे योगिर्भिदृष्टो ब्रह्मणि नात्र संशयः। तस्यावताररूपाश्चाष्टौ विघ्नहरणा स्मृताः। स्वानन्द भजनेनैव लीलास्तत्र भवन्ति हि। माया तत्र स्वयं लीना भविष्यति सुपुत्रक। संयोगे मौनभावश्च समाधि प्राप्यते जनैः। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्म निवृत्ति प्राप्यते परा। योगात्मक गणेशानो ब्रह्मणस्पति वाचकः। तत्र शान्ति समाख्याता योगरूपा जनैः कृता। नानाशान्तिप्रभेदश्च स्थाने स्थाने प्रकथते। शान्तिनानां शान्तिरूपा सा योगशान्तिः प्रकीर्तिता। योगस्य योगता दृष्टा सर्वब्रह्म सुपुत्रक। न योगात् परं ब्रह्म ब्रह्मभूतेन लभ्यते। एतदेव परं गुह्यं कथितं वत्सते लिखं। भज त्वं सर्वभावेन गणेशं ब्रह्मनायकं। पुत्रपौत्रादिप्रदं स्तोत्रमिदं शोकविनाशनं। धनधान्यसमृद्ध्यादि प्रदं भावी न संशयः। धर्मार्थकाममोक्षाणां साधनं ब्रह्मदायकं। भक्तिदृढकरं चैव भविष्यति न संशय। इति मुद्गलपुराणान्तर्गतं गणेशावतार स्तोत्रं सम्पूर्णं। स्तोत्रं सम्पूर्णम्। अनन्ता अवतारश्च गणेशस्य महात्मनः। न शक्यते कथां वक्तुं मया वर्षशतैरपि। संक्षेपेण प्रवक्ष्यामि मुख्यानां मुख्यतां गतान्। अवतारांश्च तस्याष्टौ विख्यातान् ब्रह्मधारकान्। वक्रतुण्डावतारश्च देहिना ब्रह्मधारकः। मत्सरासुरहन्ता स सिंहवानगः स्मृतः। एकदन्तावतारो वै देहिनां ब्रह्मधारकः। मदासुरस्य हन्ता स आखुवाह।